मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरुष्यति अथ चेत् त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि। आदिशक्तेः भगवत्याः भक्त्याः संभृते राष्ट्रप्रेम्णा च परिप्लाविते एतस्मिदङ्के भवतां प्रियदर्शकानां सप्रणामं स्वागतम्। अहमस्मि नीतीश भारद्वाजः। नवरात्र पर्वव्रतं सश्रद्धं साधयन्तः संस्कृत समीक्षकाः दर्शकाः सविनयपरां प्रणतिम् अत्र प्रस्तौमि। एषा लता नामधेया अहम्। लते, सञ्चरणपरे संसरणशीले च एतस्मिन् संसारे प्राणिजीवने वा सकलमपि कार्यजातमस्ति कालाधीनम्। आम्, सर्वथा सत्यं सिद्धं सम्भाषितं भवता। रूपं भवतु यौवनं वा जीवनं भवतु धनसंग्रहः वा न हि कश्चिदपि कालम् अतिक्रान्तुं समर्थः खलु। कालगतेः एतामेव क्षणभङ्गुरतामालोक्य महर्षिभिः वास्तविकतायाः आश्रयणपरः मार्गः श्रेयस्करः प्रतिपादितः। अतः विद्याविनयसम्पन्नाः सफलाः धीरपुरुषाः न कदाचिदपि अहङ्कारम् आश्रयन्ति। आम्, एतदेव तत्त्वं शिक्षयति प्रतिपादयति च अद्यतनं सुभाषितम्। जराजीर्णानि रूपाणि रोगार्तानि वपुंषि च आयुंषि काललीढानि दृष्ट्वा कस्य भवेन्मदः। जरा अर्थात बुढ़ापे से जीर्ण रूप को, रोग से क्षीण शरीर को और काल से ग्रस्त आयु को देखकर भला किसे स्वयं पर अभिमान बचा रह सकता है। अर्थात इस नश्वर संसार में अभिमानी होना निरी मूर्खता ही है। Who on earth can feel proud of their physical beauty when they see around them beauties distorted by old age, bodies rendered pale by debilitating diseases, and the aged awaiting death? In this fragile world, it is sheer foolishness to feel proud of one's physical possessions. लते, धर्मग्रन्थेषु सुष्ठु प्रतिपादितमस्ति यत् कर्मणि एव अस्माकम् अधिकारः, फलं तु भवति भाग्याधीनमिति। सर्वथा सत्यम्। अतएव वयमपि कर्मणि एव श्रमं कुर्वन्तः अग्रिमं क्रमं प्रस्तुमः प्रवाहि वार्ता रूपम्। देशं रक्षोत्पादक क्षेत्रेषु स्वावलम्बनयुतं विनिर्मातुं रक्षामन्त्री राजनाथ सिंहः शताधिकोत्पादानाम् एकां सूचीम् अनुवर्तितवान्, येषां च भारते निर्माणाय सज्जा कृता अस्ति। रक्षाक्षेत्रे आत्मनिर्भरताम् अवाप्तुम् एतत् बृहत् निर्णयरूपेण अवलोक्यते। संसदः वित्तसंकल्पसत्रम् अनिश्चितकालाय स्थगितम्। वित्तसंकल्पपत्रस्य सत्रावधौ लोकसभायां 13 विधेयकानि पारितानि, राज्यसभायां च 11 विधेयकानि पारितानि। लोकसभायां 39%, राज्यसभायां च 99.80% कार्यम् अभवत्। उत्तरभारतस्य अधिकानि राज्यानि अद्यत्वे प्रचण्डग्रीष्मेण उष्णवायुना च ग्रस्तानि सन्ति। ऋतुविभागेन अनेकेषु राज्येषु आतपप्रवाहस्य सञ्चेतना प्रसारिता। भारतीय ऋतुविज्ञानविभागानुसारम् उत्तरपश्चिमभागेषु मध्यभारते च अग्रिमदिवसेषु औष्ण्यप्रकोपात् नास्ति प्रतिकारस्य अवकाशः इति विनिर्दिष्टम्। भारतीय रिजर्व बैंक इत्येतद्वारा नववित्तवर्षस्य प्रथमोपवेशने निक्षेपमित्यां न किमपि परिवर्तनं कृतं, परं प्रतिनिक्षेपमित्यां 0.40% वर्धनं कृतं। प्रतिनिक्षेपमितिः 4% संमिता, अतः परं निक्षेपमितिः विवर्ध्य 5.4% अभवत्। विश्व स्वास्थ्य दिवसावसरे दिल्लीस्थे रक्तप्राचीरे योगोत्सवस्य आयोजनं जातम्। कार्यक्रमे मुख्यातिथिः लोकसभाध्यक्षः ओम बिरलाः आसीत्। एतस्मिन् योगोत्सवे केन्द्रीयमन्त्रिभिः साकम् अनेकदेशानां राजदूताः सम्मिलिताः अभवन्। संयुक्त राष्ट्र मानवाधिकारपरिषदः रूसदेशः निष्कासितः जातः। रूसदेशस्य इतः निष्कासनप्रक्रियायाम् 58 देशाः भागं न स्वीकृतवन्तः। 93 देशैः प्रस्तावपक्षे मतदानं कृतं, तत्रैव 24 देशैः रूसस्य पक्षे मतदानं कृतम्। सर्वतः दुरापन्ने आर्थिके संकटे संपूर्ण श्रीलंकायां विरोधप्रदर्शनानि अनुवर्तन्ते। श्रीलंकाम् आर्थिकसंकटात् मोचयितुं भारतपक्षतः वस्तुतः बहुविधसाहाय्यं प्रदीयमानमस्ति। नीतीश, अस्माकं भारतं सनातनचिन्तनं च समग्रं वस्तुतः विविध पर्वपरम्परा परिपोषकम् अस्ति।
एतासां परम्पराणां परिपालनस्य सुदीर्घः इतिहासः अस्ति। तासु एव इतिहासभूतासु परम्परासु अद्य शाक्तपरम्परायाः इतिहासं समहत्वप्रतिपादनम् एतद् वृत्तमाध्यमेन अवलोकयामः। भारते शाक्तपरम्परा प्राचीनकालादेव विद्यमाना अस्ति। शाक्ताः अर्थात् शक्तेः उपासकाः अनुयायिनश्च। अत एव एतस्यां शाक्तपरम्परायां शक्तितत्त्वस्य एव पूजार्चनादिकं भवति। वस्तुतः तु शाक्तधर्मः शक्तेः साधनायाः विज्ञानम् अस्ति। एतस्य धर्मस्य मतावलम्बिभिः शाक्तधर्मः प्राक्तनात् वैदिकधर्माद् अपि प्राचीनः मन्यते। एतस्य धर्मस्य विकासः वैदिकधर्मेण सह एव सनातनधर्मे वैदिकधर्मस्य समावेशनस्य आवश्यकतायाः कारणेन अभवत्। एषा परम्परा सनातनधर्मे पूजायाः प्रमुखं स्वरूपम् अस्ति। यः धर्मः साम्प्रतं हिन्दूधर्मः इत्येवम् उच्यते। एतस्य हि धर्मस्य तिसृषु अन्तःप्रवाहितासु परस्परव्यापिधारासु विभाजनं भवितुं शक्नोति। एतासु भगवतः विष्णोः उपासना वैष्णववादः, भगवतः शिवस्य उपासना शैववादः, देव्याः शक्तिरूपस्य उपासना शाक्तवादः च इत्येवम् अभिधीयते। शाक्तसम्प्रदाये भगवती दुर्गा एव जगतः पराशक्तिः सर्वोच्चदेवी च मन्यते। मार्कण्डेयपुराणे देव्याः उपासनायाः पद्धतिः वर्णिता अस्ति। अत एव मार्कण्डेयपुराणं शाक्तसम्प्रदायस्य पुराणम् अपि कथ्यते। शास्त्रेषु लिखितम् अस्ति, मातरः सर्वभूतानां गावः। अनेन कारणेन एव आर्यसंस्कृत्याम् उत्पन्नानां शैव, शाक्त, वैष्णव, गाणपत्य, जैन, बौद्ध, सिक्ख इत्यादीनां धर्मसम्प्रदायानाम् उपासनापद्धतिषु भिन्नतायाः अनन्तरम् अपि सर्वेषां सम्प्रदायानां धेनुः प्रति सम्मानस्य भावः अस्ति। शक्तेः उपासकाः मन्यन्ते यत् जगतः सर्वोच्चशक्तेः केन्द्रं जननी अस्ति। अत एव ते देव्याः विभिन्नरूपाणां दुर्गा, काली, ललितेत्यादीनाम् अर्चनां कुर्वन्ति। चैत्रनवरात्रावसरे शारदीयनवरात्रक्रमे च दुर्गायाः नवरूपाणां विशेषाराधना क्रियते। सकले अपि देशे 51 शक्तिपीठानां विशेषमहत्त्वम् अस्ति। अत्र देव्याः विभिन्नरूपाणां शक्तिरूपे पूजा भवति। जगतः अनेकेषु धर्मेषु ईश्वरस्य कल्पना पुरुषरूपेण एव जाता, परं शाक्तधर्मः अद्वितीयः धर्मः अस्ति, यस्मिन् सृष्टेः रचनाकर्त्री जननी मन्यते। अत एव वक्तुं शक्यते यत् शाक्तपरम्परा भारतस्य प्राचीनपरम्परासु अन्यतमा अस्ति, यस्याः उल्लेखः सिन्धुसभ्यतायां मातृदेव्याः पूजायाः प्रमाणरूपेण अभवत्। गिरीशमिश्रविहितं मुकुलद्विविध्यनुदितं स्वराङ्कितं च वार्तावलिवृत्तं DD न्यूज़। दर्शकाः, भारतस्य वेदादिकम् अद्भुतं ज्ञानं प्राचीनकालादेव सकलमपि जगत् सम्मोहयति। अत्र परम्परा पोषकाणां विदुषामेव अनुसन्धानपरं प्रयत्नबलमस्ति, यन्माध्यमेन इदानीमपि सनातनी, वैज्ञानिकी च वैदिकी ज्ञानपरम्परा जीवन्ती अस्ति। साम्प्रतमपि सन्ति अनेके भारतीय परम्परा परिपोषकाः विद्वांसः। तेषु एव अन्यतमेन भारतीय दर्शन परिषदः सदस्य सचिवेन प्रोफेसर सच्चिदानंद मिश्रेण सह साधितः विशेषः साक्षात्कारः अधुना प्रस्तूयते।
वार्तावल्याः साक्षात्कारप्रभागार्थम् अद्य अस्मत्समक्षम् उपस्थितः अस्ति भारतीयदार्शनिकानुसन्धानपरिषदः सदस्यसचिवः विविधदर्शनशास्त्रपारङ्गतः वस्तुतः आचार्यः प्रोफेसर् सच्चिदानन्दमिश्रवर्यः। महोदय, भवतां स्वागतं वार्तावल्याः कार्यक्रमे। मम प्रथमः प्रश्नः यत् विविधशास्त्रपारङ्गतता भवति वस्तुतः, तत्रापि दर्शनशास्त्रपारङ्गतता भवति नाम अधिका। तर्हि दर्शनशास्त्रसम्बद्धः एव मम प्राथमिकः प्रश्नः यत् साम्प्रतं नाम तन्त्रमययुगः अस्ति यत्र नाम दर्शनविमुखता जनेषु दरीदृश्यते। तर्हि कथमिव नाम तेषाम् उच्चतत्त्वप्रतिपादकानां नाम पाश्चात्यादीनां दर्शनानां नाम तत्त्वं नाम ग्राह्यं भवेत्, तदर्थं कथमिव प्रासङ्गिकतां परिपश्यति भवान् एतेषां समेषां दर्शनानां? महोदय, तत्र कश्चनापि युगः तथा न भवति यत्र दर्शनस्य उपयोगिता न स्यात्, प्रासङ्गिकता न स्यात्। सर्वमपि दर्शनं जीवनदर्शनं भवति। जीवनदृष्टिम् आधारीकृत्य सर्वोऽपि लोकः जीवति। तर्हि का जीवनदृष्टिः केन स्वीकृता इति विचारणीयं भवति। पाश्चात्यजीवनदृष्टिः यदा उच्यते सा पाश्चात्यजीवनदृष्टिः काचित् अतिरिक्ता भवति। काचित् अतिरिक्ता भवति नाम सा वैज्ञानिकजीवनदृष्टिरूपेण प्रतिपादिता विद्यते। वैज्ञानिकजीवनदृष्टिर्नाम भूतम् आधारीकृत्य प्रवर्तते, भौतिकं जगत् आधारीकृत्य प्रवर्तते। अत एव एवं वयं चिन्तयामः यत् सर्वमपि भौतिकं जगदिदमस्ति, दर्शनविहीनं जगदस्ति, परन्तु एवं नास्ति। भौतिकं यत् जगदस्ति तदपि दर्शनविहीनं नास्ति। अत एव तत्रापि दर्शनमस्ति। अत्र भारतीयपरम्परायां यानि दर्शनानि सन्ति तानि सर्वाण्यपि दर्शनानि काञ्चन जीवनदृष्टिम् आश्रित्य, काञ्चन जीवनपद्धतिम् आश्रित्य प्रवर्तन्ते। अत एव तस्य अनुसर्तारः अपि तां जीवनदृष्टिं, तां जीवनपद्धतिम् आश्रित्य जीवनं यापयन्ति। अत एव किम् उचितमस्ति, किम् अनुचितमस्ति एतत् सर्वं विचारयितुमपि दर्शनस्य उपयोगः भवति। अतः दर्शनस्य उपयोगः सर्वस्मिन्नपि युगे विद्यते, यतोहि दर्शनं सर्वदापि प्रश्नान् निर्माति। प्रश्नान् निर्माति चेत् तर्हि तेषां प्रश्नानां किं समाधानं स्यात्, कया रीत्या किं सत्यमस्ति, किम् उचितमस्ति, किम् अनुचितमस्ति, एतत् सर्वमपि दर्शनशास्त्रान्तर्गतमेव। अत एव इदानीम् उच्यते राजनैतिकदर्शनं किमपि भवति। दर्शनस्य कश्चन एतादृशोऽपि प्रभागः विद्यते यदुच्यते राजनैतिकदर्शनं, सोशियो पोलिटिकल् फिलासफी इत्युच्यते आङ्ग्लभाषायां। तस्यापि इदानीं महत्त्वं विद्यते, यतोहि तदपि समाजस्य कथा विकासः भवेत्, सर्वेषां लोकानां कथं विकासः भवेत्, एतत् सर्वमपि दर्शनदृष्ट्या एव विचार्यते। यतोहि अन्यथा तु दर्शनदृष्ट्या न विचार्यते चेत् तर्हि सर्वोऽपि लोकः एकैव पद्धत्या जीवनं यापयत्, परन्तु एवं तु न भवति। सर्वोऽपि लोकः इदानीम् अस्मिन्नपि युगे सर्वोऽपि लोकः एकैव जीवनपद्धत्या जीवनं नैव यापयति। भिन्नां रीतिम् आश्रित्य जीवनयापनं दृश्यते। केचन तावत् एवं स्वीकुर्वन्ति अस्माल्लोकात् परं किञ्चिन्नास्ति, अत एव अस्मिन्नेव लोके सर्वमपि प्राप्तव्यं, तया रीत्या एव जीवनं यापनीयं। तत्रापि चार्वाकजीवनपद्धतिरपि सर्वथा तादृशी एव विद्यते। तत्र स्वार्थपर एव सर्वोऽपि लोकः भविष्यति इत्यपि नास्ति, यतोहि तत्रापि कश्चन विभागः अस्ति, किञ्चित् वैशिष्ट्यमस्ति। तत्रापि दर्शनस्य किमपि अपूर्वं वैशिष्ट्यं भवति, यत्र एवं चिन्त्यते यत् यद्यपि अस्मात् लोकात् परः कश्चन लोकः नास्ति, परन्तु तदानीमपि सम्यक्तया जीवनयापनं कर्तव्यम्। एवमपि विचारः विद्यते। संस्कृतवाङ्मयं यदि कश्चित् परिशीलयेत् तदानीं नाम संस्कृतसाहित्यशास्त्रादिकं यत् सर्वम् अस्ति तस्य वैभवं नाम कश्चन अपि नाम ज्ञातुं शक्नुयात्।
परन्तु नाम दर्शनशास्त्रपारङ्गतता भवती अस्ति, अत एव अयं प्रश्नः मम यत् नाम शैवदर्शनपरम्परा या अस्ति सा ज्ञानशिखरासना इति नाम ज्ञानशिखरासनस्था इति उच्येत, तर्हि तस्य नाम वैभवं नाम सम्मुखम् आयायात् इति। परन्तु अद्वैतदर्शनादीनां यथा वैभवं समाजे नाम पूर्वत्र आसीत् अथवा इदानीमपि तथा नाम सर्वत्र प्रसृतमस्ति, तथा कश्मीरशैवदर्शनपरम्परायाः प्रसृतिः नास्ति इति विश्वविद्यालयादिषु नाम विभागाः तथा सन्ति अपि तर्हि न्यूनाः सन्ति, अथवा नाम दर्शनशास्त्राध्ययनक्रमे अथवा अध्यापनक्रमे तस्य तथा नाम कथमिव न तत्र श्रद्धाधिक्यं दृश्यते इत्यत्र किं मूलं भवान् मनुते? शस्त्रेण रक्षिते राष्ट्रे शास्त्राभ्यासः प्रवर्तते। इदं दर्शनं वस्तुतः कश्मीरे जनिम् अलभत्। पुनश्च तदानीं बौद्धदर्शनमपि पश्यतु भवान्, बौद्धदर्शनस्यापि भूमिः वस्तुतः कश्मीरतः प्रारभ्य मिथिलां यावत् पुनश्च एवं रीत्या तस्य प्रारम्भः आसीत्, तस्य व्याप्तिरासीत्। परन्तु एतावान् यः देशः सः देशः आक्रामकैः बहुभिः तत्र धृतः, अत एव बहुधा आक्रमणानि सञ्जातानि। अत एव एतेषां दर्शनानां कथञ्चन लोपः सञ्जातः, तथा आचरणे नासीत्, पुनश्च तथा व्यवहारेपि नासीत्, शास्त्रेषु केवलं संरक्षितम् आसीत् इदं दर्शनम्। अत एव पश्यतु मध्वदर्शनं यद्भवति, यत् प्राचीनकालात् आरभ्य यावत् इदानीं यावत् अस्य दर्शनस्य विषये तथा चर्चापि नासीत्, प्रसिद्धिर्नासीत्, यतोहि इदं दर्शनं वस्तुतः साधनामार्गरूपेण स्थापितमासीत्। साधनायां तु सर्वेषां प्रवेशः न भवति, ये तावत् दीक्षिताः भवन्ति तेषामेव तथा प्रवेशः भवति। अत एव अस्य दर्शनस्य तथा प्रसिद्धिर्नासीत्, लोके प्रसिद्धिर्नासीत्। पुनश्च 20शताब्द्यां दर्शनानां परिचायकरूपेण ये ग्रन्थाः लिखिताः सन्ति तत्रापि उपेक्षा अस्य दर्शनस्य दृश्यते, तथा अस्य दर्शनस्य समावेशः नास्ति। भारतीय दर्शनम् इति लिखितं बलदेवोपाध्याय महोदय, तत्रापि अस्य अत्यन्तं परिशिष्टे एव उल्लेखः विद्यते। अत एव अनया रीत्या ग्रन्थाः ये सन्ति तेषु अस्य ग्रन्थस्य अस्य दर्शनस्य तथा समावेशः नैव कृतः। नाम यत् अत्यन्तगूढं भवति गूढं भवति, अत एव इदानीं तु अस्य दर्शनस्य पठनमपि भवति, पाठनमपि भवति, अनेकाः कार्यशालाः अपि आयोज्यन्ते विविधेषु विश्वविद्यालयेषु। भारतीय दार्शनिक अनुसन्धान परिषदापि अनेकाः कार्यशालाः आयोजिताः इदं दर्शनं समाश्रित्य। नवजीवन रस्तोगी महोदयाः तत्र सन्ति लखनऊ प्रान्ते, तैः संयोजिताः कार्यशालाः विविधाः आयोज्यन्ते। पुनश्च अनेकत्र तत्र दक्षिणभारतेपि इदानीम् अस्य प्रवेशः भवति, पाठनं भवति। इदानीं प्रायशः अस्य दर्शनस्य महत्त्वम् अभिवर्धमानमस्ति। नवग्रन्थाः लिख्यन्ते, पुनश्च वैज्ञानिक विचारधारया साकम् अस्याः विचारधारायाः किमपि अपूर्वं सामञ्जस्यं प्रतिभाति। अत एव अस्य ग्रन्थस्य, यतोहि अत्र यदुच्यते ज्ञानम्, इच्छा, क्रिया, एताः तिस्रः सन्ति। एतेषां त्रयाणामपि समावेशः एकत्र कर्तुं शक्यः। ज्ञानक्रिये शिवेन ऐक्यात् एवम् उच्यते। शिवेन ऐक्यात् ज्ञानं क्रिया न भवति इति कश्चन सिद्धान्तः आसीत्। अत्र तु ज्ञानं क्रिया अपि भवति, क्रिया ज्ञानयोर्भेदः नास्ति इत्यपि इति कश्चन सिद्धान्तः विशिष्टः प्रतिपादितः। तस्य सिद्धान्तस्य इदानीं वैज्ञानिकदृष्टिकोणेन साकमपि समन्वयः कर्तुं शक्यः इति प्रतिभाति। अत एव अनेके विद्वांसः, यतोहि इदानीम् एवमपि विचारधारा समायाति यत् सर्वमपि इदं जगत् चेतनातः समागतमस्ति। तर्हि चेतनातः समागतमस्ति, चेतनात् आचार्यशङ्करस्य यद्दर्शनम् उच्यते तद्दर्शनं वस्तुतः अद्वैतदर्शनमस्ति, परन्तु सच्चिदानन्दरूपेण तस्य ब्रह्मणः परिचयः दीयते। परन्तु सा चेतना एतादृशी चेतना न भवति या अस्माभिरनुभूयते।
यतोहि तथा परिष्क्रियते मधुसूदन सरस्वत्यादिभिः चित् नाम अचित् भिन्नं यद्भवति तच्चित् भवति। तर्हि निषेधात्मकरूपेण तस्य परिष्कारः क्रियते, अत्र तु भावात्मकरूपेण परिष्कारः क्रियते। इदं किञ्चित् अपूर्वं दर्शनम् आधुनिकविचारधारया साकं समन्वितमिव भवति। अत एव इदानीम् इदं दर्शनं समाश्रित्य अनेके शोधाः क्रियन्ते, विचाराश्च क्रियन्ते, लेखाश्च विलिख्यन्ते विविधैः आचार्यैः। महोदय, भवदीयैः अनुभवकथनैः नूनम् अस्मादृशाः अथ अन्ये येऽपि संस्कृतप्रियाः सन्ति, नाम ते भाषाप्रियाः भवन्तु वा ज्ञानप्रियाः, ते सर्वेपि कृतकृत्याः नाम अनुभवेयुः इति कृत्वा अहं विज्ञापयामि भवत्समक्षं धन्यवादः वचांसि। दर्शकाः, संस्कृतभाषायां कृतं समुचितम् अध्ययनं बहुविधशास्त्राणाम् अध्ययनाय वैज्ञानिकविषयेषु च अनुसन्धानाय अपि बहु उपकारकं भवति। अतः अध्येतव्या एषा हि भव्या दिव्या संस्कृता च भाषा सर्वैः। दर्शकाः, एतस्यामेव सरण्यां स्मारयामः वयं सर्वान् यत् स्पर्धागीतमालायाः एतत् पाक्षिकं गीतं न हि विस्मरन्तु भवन्तः। लाखों हैं यहाँ दिल वाले और प्यार नहीं मिलता, आँखों में किसी की वफा का इकरार नहीं मिलता। दर्शकाः, एतस्य गीतस्य मौलिकानुवादः एतस्य मासस्य 11 दिनाङ्कं यावत् अस्मभ्यं प्रेषणीयम्। विजेतॄणामुद्घोषणं च ततः 16 दिनाङ्के अर्थात् अग्रिमे अङ्के करिष्यते। लते, अस्मदीया वार्तावली स्नेहभरितानां दर्शकानाम् अनुरागं पत्रमाध्यमेन अपि वारं वारं व्यापकतया अनुभवति। दर्शकाः, वार्तावली कृते भवतां सर्वेषाम् एवंविधं स्नेहप्रदर्शनं सततं वृद्धिम् एतु। दर्शकाः, भगवत्याः आदिदेव्याः आराधनमयः ननु एषः कालः। तस्याः अभयकरस्वरूपं सर्वेभ्यः अभयं प्रदद्यात् इत्येव आकाङ्क्ष्य सर्वेभ्यः च सौख्य समृद्ध्यर्थं शुभचिन्तनपूर्वकं प्रयामः वयं। नमो नमः। अयि जगदम्ब मदम्ब कदम्ब वनप्रियवासिनि हासरते शिखरि शिरोमणि तुङ्ग हिमालय शृङ्गनिजालय मध्यगते मधु मधुरे मधुकैटभ गञ्जिनि कैटभ भञ्जिनि रासरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते ऐशतखण्ड विखण्डित रुण्ड वितुण्डित शुण्ड गजाधिपते रिपुगज गण्ड विदारण चण्ड पराक्रम शुण्ड मृगाधिपते निज भुज दण्ड निपातित खण्ड विपातित मुण्ड भटाधिपते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते।